प्रातिः प्रातिर्दश दक्षिणा दक्षिणा दश प्रातिः प्रातिर्दश दक्षिणा दश दक्षिणा दक्षिणा दश दश दक्षिणा दश दश दक्षिणा दश दश दक्षिणा दक्षिणा दश दश दक्षिणा दक्षिणा दश प्रतीतिः प्रतीतिर्दश दक्षिणा दक्षिणा दश प्रतीतिः प्रतीतिर्दश दश प्रतीतिर्दश दश प्रतीतिर्दश दश प्रतीतिर्दश प्रतीतिर्दश दश प्रतीतिः प्रतीतिर्दशोदीतिरुदीतिर्दश प्रतीतिः यो वेदादोः परः प्रोक्तो वेदान् वेद प्रतिष्ठितः तस्य प्रकृतिरेनस्य यः परः स महेश्वरः चरणारविन्दयोः वेदोक्तम् सुवर्णदिव्यमन्त्रविष्णुम् समर्पयामि नमस्करोमि ईशानः सर्वविज्ञानाम् ईश्वरः सर्वभूतानाम् ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदाशिवो संस्कारम् समर्पयामि चक्रम् धारयामि चाभरम् वीडयामि गजानारोहयामि इष्कानारोहयामि आन्दोलिकानारोहयामि समस्तदेवोपचार भक्तोपचार राजोपचार पूजान् समर्पयामि श्रीमदखिलाण्डकोटि ब्रह्माण्ड नायकाय सच्चिदानन्द विग्रहाय श्रीकन्दुकूरि वंशपयः पारावार सुधाब्धि चन्द्रशेखराय यमनियमासन प्राणायाम प्रत्याहार ध्यान धारण समाध्यष्टाङ्ग योग भूमिका विहाराय सर्वेषाम् भक्तजनानाम् साञ्जलिबद्धम् च प्रत्यहम् साहस्रनमस्कृतीम् समर्पयामः ॐ नमः शिवाय नमः नमः पार्वती हर हर महादेव समर्पयामि मन्त्रहीनम् क्रिया हीनम् भक्ति हीनम् परमेश्वराय पूजितमया देवः परिपूर्णम् गुरुया जानवान षोडशोपचार पूजाम् भगवान् सर्वात्ममामहे देवता सुप्रेत सुप्रसन्न वरद भवतु एतत्त्वम् श्री परमेश्वराय नमः समस्त सुमङ्गलानि भवन्तु नमस्ते पद्मनाभाय नमो पद्मवासिने पद्मासनस्थ देवाय शिवानन्दाय ते नमः नमः शिवानन्द नमो यतीन्द्र सन्मार्गदर्शी मम देशिकेन्द्र रमाम्यहम् प्रचरणारविन्दौ कृपाकटाक्षम् कुरु देव नित्यम् श्रीगुरुदेवले काशीरचनम् कोरुतुम्